ओम श्री गणेशाय नमः। श्री परमात्मने नमः। ओम यस्य स्मरणमात्रेण जन्म संसार बंधनात् विमुक्तये नमस्तस्य विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेक रूप रूपाय विष्णवे प्रभविष्धिष्ठिरोवाच एकं देवतं लोके किं वाप्येन परायणम् स्तवन्तं कमकमर्चन्तं प्रापुर्युर्मानवः शुभं को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपनमुच्येत जन्म संसारबन्धनात्। भीष्मोवाचः जगत्प्रभुं देवदेवं मनमन्तं पुरुषोत्तमं स्तवन्नाम शास्त्रेण पुरुषः तथ्योत्थितः तमेव चारयन्नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तवन्नमतयश्च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तवन्नित्यं सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवाम् एषं मे सर्वधर्माणां धर्माधिकतमो मतः यद्भक्त्या पुण्डरीकाक्ष स्तवेरच्चरे नरः सदा परमं यो महत्तेजं परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यो परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं देवतं देवतानां च भूतानां यो व्ययः पितः यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मत्प्रियं यान्ति पुनरेव युवक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णो नाम सहस्रं मे शृणु पापभयाप्यहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ओम विश्वं विष्णु षट्कारो भूतभव्यभवत्प्रभु भूतकृत भूतभृतभावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानः पुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवस्य पुरुषोत्तमः सर्वः सर्वः शिवः स्वाणुर्भूतारि निधिरव्ययः संभवो भावनो भर्ता प्रभवः प्रभुरीश्वरः शंभुः शंभुरादित्य पुष्पराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमम् अप्रमेय ऋषिकेशो पद्मनाभो मरप्रभुः विश्वकर्मा मनत्तष्टा स्तविष्टा स्तिविरुध्रुवः आग्राः शाश्वतः कृष्ण लोहिताक्षः पत्रर्दनः प्रभुतः स्त्रीबुद्धामं पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमा अनुत्तमो धुरादर्श कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्मः विश्वरेता प्रजाभवः अहं संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धि सर्वादिरुचितः वृखाकपरिमेयात्मा सर्वयोगी विनिस्मृतः वसुर्सुमनः सत्य सम्माता सम्मितः समः अमोघः पुण्डरीकाक्षो वृखकृमा वृखाकृतिः रुद्रो बहुशिरा बभ्रो विश्वयोनि शुचिस्रवाः अमृतः शाश्वतः साणुर्वराराहो महात्तपाः सर्वज्ञः सर्वविशुद्धानां वृक्षसेनो जनार्जना वेदो वेद वेदांगो वेदांगो वेदविद कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्षो कृताकृतः चतुरात्मा चतुर्व्यूहा चतुर्दुष्टः चतुर्भुजः भाजनभोजनं भोक्ता सह जिष्णु गदादिजः अनघो विजयो चेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनः प्रांशुर्मघोगः शुचिरर्जितः अतीन्द्रः संग्रह सर्गो धर्मात्मा नियमो यमः वेद्यो वेद सदा योगी वीरः माधवो मधुः अतीन्द्रो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिदृश्ये वपु श्रीमान् मेयात्मा महाधिकृत महीश्वासो महीभर्ता श्रीनिवासां सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदापतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृतः सर्वतिक्सिंहः सन्धाता सन्धिमान् स्थिरः
अजो दुर्मणः सात्वा विश्वरात्मा सुरारिः गुरुगुरुत्तमो धाम सत्य सत्यपराक्रमः निमिखो निमिखो वागी वाचस्पतिरुदारणी अग्रणी महाग्रणी श्रीमान् नान्यो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् अवर्त निवृत्तात्मा समर्थः संवर्धनः अंहं संवत्सरो वर्हि नरो धरणीधरः सुप्रसादा प्रसन्नात्मा विश्वधक् विश्वभक् विभु सत्कर्ता सत्कृता साधुर्जिष्णो नारायणो नरः असंख्यो प्रेयात्मा विशिष्ट सृष्टिकिच्चिचिः सिद्ध्यर्थ सिद्ध संकल्प सिद्धिदः सिद्धि साधनः वृका ही वृकहो विष्णु वृक पर्वा वृकोद्धरः वर्धनो वर्धमानश्च विविक्तः सृष्टिसागरः सुवजोतुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नेकरूपो बृहद्रूप सुपविष्टः प्रकाशनः ओज्यश्चोद्युतिधरः प्रकाशात्मा प्रतापवान् रिद्धश्चाक्षरो मंत्रः चंद्रा शुभ्रग्रहद्युतिः अमृतासो सद्भावो भानुः शशिबिन्दु सुरेशरः औखदं जगतः सेतु सत्यधर्म पराक्रमः भूतभव्यभवन्नाथ पवनः पावनो नलः कामः कामकृतिकान्तः कामः कामप्रदप्रभोः युगार्धिकार युगावर्तो नेकमायो महासन अदृश्यो व्यक्तरूपश्च सहजित्रो जितनन्जितः इष्टो विशिष्टशिष्टे स शिखण्डी नखभो वृखः क्रोधः क्रोधकृत्कृता विष्णुबाहु महीधरः अच्युतः प्रथितः प्राण प्राणदो वासवानुजः अपानिधरनिष्ठाना प्रमत्तः प्रतिष्ठितः स्कंदः स्कंधरो युर्धो वायुर्धो वायुवाहन वासुदेवो बृहद्भानुरादिदेवो पुरंदरः अशोकस्तारणस्तार सूर सौरिजनेश्वरः अनुकूलः सताव्रतः पद्मी पद्मनिवेक्षणः पद्मनाभो वृंदाक्ष पद्मगर्भः शरीरभृत् महारुद्धो वृद्धात्मा महादक्षो गरुडध्वजः अतुलः सरभो भीमः सरमज्ञो हविर्हविः सर्वलक्षणलक्षण्यो लक्ष्मीमानसमितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरो हसः महीधरो महाभागो वेगमानवितासनः उद्भव क्षोभणो देव श्रीगर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुवः व्यवसायो व्यवस्थानस्थानदस्नानदो ध्रुवः परिद्धिः परमतत्तुष्ट पुष्ट शुभलेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः सत्यमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रवणः प्रथुः हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुरधो ध्वजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रह उग्रः वत्सक्षरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावणव्राणो प्रमाणं बीजमव्यय अर्थोनर्थो महाकेशो महाभोगो महाधनः अनिर्विष्णु स्तिविष्टो भू धूर्मयूखो महामखः नक्षत्रेम नक्षत्री क्षमोच्छाम समीहन यज्ञ इज्यो महीयज्ञ क्रतुः सत्रस्तां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं श्रुत सुमुख सूक्ष्म सुबोध सुहृत सुहृत् मनोहरो चित्कोधो वीरबाहु विदारणः स्वापनः स्वपयो व्यापी नेकमात्मा नेककर्मकृत् वत्सरो वत्सलो वस्ति रत्नगर्भो धनेश्वरः धर्मको धर्मकद्धर्मी सदसदशतमक्षरम् अभिज्ञाता सहस्रांशो विधाता कृतलक्षणः गभस्तनेमि सस्तस्तं सिंहो भूतमहेश्वर आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपितर्गोप्ता ज्ञानगम्य पुरातना शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपोमुक्तः सोम पुरुजित्तः पुरुषोत्तमः विनियोजः सत्यसन्धो दर्शांस सत्यतां पतिः जीवो विनियतां साक्षी मुकुंदो मतविक्रम अम्भो निद्रात्मा महो दधीयसोन्तकः अजो महाह्रस्वभावो जितमित्रा प्रमोदनः आनंदो नंदनो नंद सत्यधर्मा त्रिविक्रम महर्षि कपिलाचार्य कृतज्ञो मेदनीपतिः त्रिपात्रिद्वाध्यक्षो महासंघः कृतान्तकृत् महावराहो गोविंदो सुवीक्षण कनकांदगीः गुह्यो गभीरगहनो गुप्तश्चक्रगदाधरः वेद्यासांगोचितः कृष्णध्रुः संकर्णयोच्चितः वरुणो वारुणो वृक्ष पुष्पराक्षो महामना भगवान भगहानंदी वनमाली हलायुधा आदित्या ज्योतिरादित्य सह जिष्णु गतिसत्तमम्
सुधन्वाखंड परसो दारुणो द्रविणप्रद दिवस्कर सर्ग रघुव्याचो वाचस्पति नियोजन त्रिसामः सामघ साम निर्वाण भेकजं विकत् संन्यास क्रमच्छ वासान्तो निष्ठा शांतिपरायणः शुभांग सांदिदा सृष्टा कुमुंदः कुबलेक्षयः गोहितो गोपितर्गोप्ता वृखभाक्षो वृखप्रिय अनावर्ती निवृत्तात्मा संक्षेक्ता क्षेमकृच्छवः श्रीवत्सवक्षा श्रीवासा श्रीपतिः श्रीमतीं वराः श्रीधः श्रीधः श्रीनिवास श्रीनिधि श्रीविभावना श्रीधर श्रीकृह श्रेय श्रीमुल्लोकत्रयाश्रय स्वक्ष स्वंगनुसतानंदो नंद ज्योतिर्गणेश्वर विजयात्मा विधेयात्मा सत्कीर्ति न संशयः उदयण सर्वत्रक्षो नीसम शास्त्री स्त्री स्थिर भूषयो भूषण भूतिर्विशोकः शोकनाशनः अर्चित्मांचितः कुंभो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रमुद्धो मत विक्रम कालनेमनिहा वीरा सौरी सूर्यजनेश्वरा त्रिलोकात्मा त्रिलोकेश केशवः केशवा हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्दिश्ये बभो विष्णु वीरो नन्तो धनञ्जय ब्रह्मण्यो ब्रह्मकृत ब्रह्म ब्रह्म ब्रह्मविवर्धन ब्रह्मविद ब्राह्मणो ब्राह्मी ब्रह्मज्ञो ब्रह्मणप्रिय महाकर्मो महाकर्मा महत्तेजो महोरगः महाकर्तुर्महायज्ञ महायज्ञो महार्हभिः स्तवः स्तवः प्रियस्तोत्रं स्तुता स्तुतोरणप्रिय पूर्णः पूर्यता पुण्य पुण्यकीर्तिर्नामयः मनोजवस्तिस्करो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुरसुमना हविः सद्गतिः सत्कृतिः सत्या सद्भूति सत्यपरायणः सूरसेनो यदुश्रेष्ठो सन्निवासा सुमायनो भूतावासो वासुदेव सर्वासुनलयो नलः दृपः दृपहो दृप्तो दृतरो दृपराचिताः विश्वमूर्ति महामूर्ति दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरक्तव्य शतमूर्ति सनातनः एकोनेक सहकाकिं यत्तत्पदमुत्तमं लोकबन्धर्लोकनाथो माधवो भक्तवत्सलः स्वर्णवर्ण हेमांगो वरंगाश्च नंगदी वीरहा विषमोहशून्यो घृताचीलशिलश्चलः अमानी मानयो मान्यो लोकसामीत्रलोकदत् सुमेधा मेधजोधन्य सत्यमेधाधराधरः तेजो वृकोधर सर्वशस्त्रभृतांबरः निग्रहो उपग्रहो निग्रहो वेग्रो नेत्रसंगो कृतागजः चतुर्मूर्ति चतुर्व्याहो चतुर्व्यूहा चतुर्गतिः चतुर आत्मा चतुर्भाव चतुर्वेग विदेकपात समावर्तो निवृत्तात्मा दुरितो दुरितक्रमः दुर्लभो दुर्लभो दुर्गो दुरावासो दुरारिहा सुवांगो लोकसरंग स्तंतस्तु विवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुंदर सुंदरो रत्नलाभो सुलोचनः अर्को वाजस्सनः श्रृंगी जयंती सर्वविजयी सुवर्णबिंदुरर्भोक्ष सर्ववागीश्वरेश्वरः महागर्तो महागर्तो महाभूतो महानिधिः कुमुदः कुंदरः कुंदः पर्जन्यो पावनो नीलः अमृत सोमृतः बभो सर्वज्ञः सर्वतोमुखः सुलभः सुहृतः सिद्धः शत्रुचित्रत्रुतापनाः न्योग्रान्दोम्बरोस्थाणोर्धारोनानिखादना सप्तचारी सप्तजिह्वा सप्तेदा सप्तवाहना अमूर्तिर्नघोचिन्तो भयकृत भयनाशना अर्हुण भृत शूलो गुणगुन्नागुरो महान् अधृत संवृत स्वाय प्रांगवंशो वंशवर्धनः भारकथकथितो योगी योगी सह सर्वकामदः आश्रमः श्रवणः समः सुपर्णो वायुवाहन धनुर्धरो धनुर्वेदो दंडो दम्यतां दमः अपराजितः सर्वसिंहो नियंता नियमो यमः सत्यवान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्राय प्रियोऽहं प्रियकृत्कीर्तिवर्धनः विहाय स जगतिर्ज्योति सर्वचित हितप्रभु रविर्विरोचनः सूर्य सविता रविलोचनः अनंतो हुतहो भोक्ता सुखेदो नेकजोग्रजः अनिर्विष्णु सदामूर्ति लोकधिष्ठानमहद्भुतं सनातनः सनातनः कपिलः कपिलप्यय स्वस्तिदः स्वस्तिकत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणा अरौद्रम कुंडली चक्री विक्रमाजितासनाः शब्दातिगः शब्दसः शरीरः सर्वरीकरः अक्रोलोपेशलो दक्षो दक्षिणां क्षमिणां वरः वीर विद्युत्तमो वीतभय पुण्यश्रवणकीर्तिनः उत्तारणो दुष्कृता पुण्यो दुःखस्वप्ननाशनः वीरः रक्षणं सन्तो जीवनः परिपस्थितः अनन्तरूपो अनन्तश्रीजितमन्युर्भयापहं
चतुरस्थो गभीरात्मा व्यदिशो व्याधिशो दिशः अनार्धिर्भूर्भुवो लक्ष्मी सुरीचो रुचिरांगदः जन्नो जन्मदार भीमो भीम भीम पराक्रम आधार नीलयोधाता पुष्पहासा प्रजागरः उद्ग्रह सत्यतापारं प्राणदः प्रवणः प्राणं प्रमाणं प्राणनीलयः प्राणभृत् प्राणजीवनं तत्त्वं तत्त्वैगात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्वस्तारं सविता प्रपितामह यज्ञो यज्ञपतिर्यज्ञ यज्ञांगो यज्ञवाहन यज्ञभृति यज्ञकृत यज्ञ यज्ञभुग यज्ञसाधन यज्ञान्तकृत गुह्य मनमन्माद एव च आत्मयोनिं स्वयं जातो वैखायन समगायन देवकी नंदनी सृष्टा चितीसा पापनाशनम शंख भृंग नंदनी चक्री संग धन्वा गदाधर रथंग पाणिरर्भोक्ष सर्वप्राहणायुधः इदीनिं कीर्तिनीतस्य केशवस्य महात्मना नामं सहस्रदिव्यानामासे शरणप्रकीर्तितं य इदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् न शुभं प्राप्नुयात् किञ्चित् सोऽहमुत्तेन मानवः वेदांगो ब्राह्मणः स्यात् क्षत्रियो विजयो भवेत् वैश्यो धन समृद्ध सदृश्य सुखमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्म अर्थार्थी चानुप्नुयात् कामाना प्राप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान इह सदोत्थाय सचित् गतमानसः सहस्रं वासुदेवस्य नाम्नमेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं प्रतिध्यानमेव च अचलां श्रियवाप्नोति श्रियं प्राप्नोतिमुत्तमं न भयं कञ्चिदो वाप्नोति वीर्यं तेजस्वी वन्दति भवत्यरोगो धुत्यमान बलरूपगुणमितान् रोगातो मुच्यते रोगात् बुद्धो मुच्येत बन्धनान् भयानमुच्यते भीतस्थो मुच्येतापन्न आपदः दुर्गाण्याति तिरसासु पृखोत्तमं स्तवं नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेव श्रियो मृत्यो वासुदेव परायणं सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानां न शुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इमं स्तवमधीयानां श्रद्धा भक्तिसमन्विता युज्यते तातु सुख शांति श्री धृति स्मृति कीर्तिभिः न क्रोधो न च मार्तस्य न लोभो न स्वामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्योश्चन्द्र नक्षत्रां खं दिशो भूर्महोद्यदिः वासुदेवस्य वीर्येण वृधतानि महात्मना ससुरासुरगन्धर्व सयक्षरोगक्षराक्षरं जगद्वसे वर्तेदं कृष्णस्य चराचरम् इंद्रियाणि मनोबुद्धि सत्तं तेजोबलं धृति वासुदेवत्वमहद्भावो क्षेत्रज्ञं क्षर एव च सर्वागमनाचार प्रथमं परिकल्पते आचार्यो प्रभवो धर्मो धर्मस्य प्रभुरुच्यते ऋषयः पितरो देवा महाभूतानि धातव जंगमं जंगदाचेदं जगन्नारायणोद्भवम् योगो ज्ञानं यथा सांख्यं विद्या सल्पादिकर्म च वेद्याशास्त्राणि विज्ञानमेतत् सर्वजनार्जनात् एको विष्णुमहद्भूतं पृथग्भूतान्यकेशवः त्रिलोकान् व्याप्तभूतानां भुङ्क्ते विश्वभुग्वयः इमं स्तवन् भगवतो विष्णो व्यासेन कीर्तितं पठेद्य इच्छेत पुरुषः श्रेयः प्राप्तसुखानि च विश्वेशमजरं देवं जगत्प्रभवमाम्यहं भजन्ति ये पुष्पराक्षं न ते यान्ति पराभवम् ओम तत्सदिति श्रीमद्महाभारते सत्सहस्रसंहितायां वैयासिक्यामानुशाकिने पार्वणि भीमयुधिष्ठिरसंवादे श्री विष्णु दिव्य सहस्रनाम स्तोत्रम्।